जय माँ कुलदेवी। जब कुल में पीढ़ी दर पीढ़ी दुख चला आए, जब विवाह, संतान, कोर्ट कचहरी के मामले, स्वास्थ्य या धन व्यापार बार बार रुक जाए, तब माँ अपराजिता का यह स्तोत्र कुल की रक्षक शक्ति बनकर हर संकट को पराजित करता है। यह पाठ उन लोगों के लिए है जो अपने वंश, कुल और जीवन की रक्षा माँ से चाहते हैं। श्री कुलदेवी अपराजिता स्तोत्रम्। जयन्ते मंगला काले भद्रकाले कपालिनी दुर्गा क्षमा शिवा धात्रे स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्रे त्वं पार्वती शुभे अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ते वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ते मंगला काले भद्रकाले कपालिनी दुर्गा क्षमा शिवा धात्रे स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्रे त्वं पार्वती शुभे अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ते वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ते मंगला काले भद्रकाले कपालिनी दुर्गा क्षमा शिवा धात्रे स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्रे त्वं पार्वती शुभे। अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्री त्वं पार्वती शुभे। अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्री त्वं पार्वती शुभे। अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां। द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्री त्वं पार्वती शुभे। अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां। द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्री त्वं पार्वती शुभे। अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां। द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ती मङ्गला काली भद्रकाली कपालिनी। दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्री त्वं पार्वती शुभे अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्री त्वं पार्वती शुभे अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्री त्वं पार्वती शुभे अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता। शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां। द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। कुलस्य व्याप्तदोषेभ्यः त्रात्री त्वं पार्वती शुभे। अपराजिता स्वरूपेण नाशयास्मत्पराभवं। गृहदारे विपत्तिषु रोगशोके विषादके मातर्मे शरणं त्वं स्याः दीनस्य कृपया सदा। नमः कुलार्तिनाशायै कुलशुद्धिप्रदायिनी सन्ततिरक्ष मां देवी सङ्कटनाशिनी शुभे। कर्मबन्धविनाशायै ग्रहपीडानिवारिणी त्वमेव परमाशा मे कुलदेवी नमोऽस्तु ते। तन्त्रदोषप्रशमिनी पीठरूपेण संस्थिता। शिवसङ्गे महाशक्ति वन्दे त्वां कुलरक्षिणी। भूतप्रेतोपद्रवेभ्यः रोगादिभ्यश्च रक्ष मां। द्वारद्वारेषु मां पातु अपराजिता नित्यदा। स्वप्ने जागरते चापि यात्रायां सङ्गमे स्थले सर्वदा पातु मां देवी दुःस्वप्नं दूरमस्तु मे। नाशयण्याः प्रिया शक्तिः रक्ष रक्ष जगदम्बिके। कुलविवादे क्लेशे च मां पातु दयालुते। यस्त्विदं पठते भक्त्या स्तोत्रं कुलरक्षणं तस्य दुःखं क्षयं याति सौख्यं चास्य वर्धते। श्रीकुलदेवी अपराजिता स्तोत्रं श्रीकुलदेव्यार्पणमस्तु।